श्रीगणेशाय नमः ध्यानं सहस्रदलपद्मस्थ सहस्रदलपद्मस्थकर्णिकावासिनीं परां प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतवाससा ईषद्धास्य प्रसन्नास्यां शश्वत्सुस्थिरयौवनां शर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां पुरन्दर उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्थायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्र्यै नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तप्रदात्र्यै च हर्षदात्र्यै नमो नमः कृष्णवक्षः स्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः सन्न्याधिष्ठादेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर् लक्ष्मी चिरोद सागरे स्वर्ग लक्ष्मीर लक्ष्मीर लक्ष्मी इन्द्रगेहे राजलक्ष्मीर नपालये गृह लक्ष्मीश्च गृहिणां गेहे चा गृह देवता माता दक्षिणा यज्ञ कामनी अदितिर् देव कमला कमलालय स्वाहा त्वं चाहविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदात्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वे भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न संभाव्यो बाध्ववैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा मातास्तान्धानां शिशूनां शैशवे सदा तथा तुम सर्वदा माता सर्वेशाता मातृहीन स्नानंदस्तु सचेजीवती दैवत तया ही नो जन कोपी न जीवते निश्चित सुप्रसन्न स्वूपं प्रसन्ना भवांबिके वैरीग्रस्त च विषय देहि महियम सनातनि वयं यावत्वयाहीना बंधुहीनश्च भिक्षुका सर्वसंपद्विहीनाश्च ताव देव हरिप्रिये राज्यं देहि श्रीयं देहि बलम देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो महियम च देहि वै कामं देहि मतिम देहि देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावां च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सह प्रणमाश्च साश्रुनेत्रो मूर्धा चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय लक्ष्मीः सन्तुष्टा सुरसंसदि यजुदैवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारद देवी ययो ये हरेः क्रोडं दृष्टा क्षीरोदशायिनः यजतुश्चैव स्वगृहं ब्रह्मेशानी च नारद दत्त्वा सुभासिशौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राज राजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां सिद्धस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखे च राजेन्द्र भविष्यति न संशय श्री इंद्रकृत महालक्ष्मी स्त्रोत्र संपूर्ण तो प्रिय दर्शकों आपको यह वीडियो कैसा लगा इसका आप नित्य पाठ करें सदैव आपके घर लक्ष्मी की कृपा बनी रहेगी अभी तक यदि आपने हमारे चैनल को सब्सक्राइब नहीं किया तो सब्सक्राइब करें शेयर करें लाइक करें मिलते हैं और अगले वीडियो में जय श्री राम